तान्तु वो जलदस्यामाः सारङ्गज्याघातकर्कशाः त्रैलोक्यनगरस्तम्भाः चत्वारो हरिबाहवः। अद्य मध्यमं काव्यं गुणीभूतव्यङ्ग्यं यत् वर्तते एवं चित्रं काव्यं यद् अवरमपि उच्यते तद्विषये काव्यप्रकाशे किं कथितम् इति प्रतिपाद्यते। तत्र गुणीभूतव्यङ्ग्यकाव्यस्य विषये एषा कारिका वर्तते। अतादृशी गुणीभूत व्यङ्ग्यं व्यङ्ग्ये तु मध्यमम्। अस्यां कारिकायां पूर्वसूत्रात् इदम् इति पदम् अनुवर्तते एवं वाच्यात् इत्यपि पदम् अनुवर्तते। पुनश्च बुधैः इत्यपि पदम् अनुवर्तते। एवं त्रयाणां पदानाम् अत्र अनुवृत्तिः भवति। अतः अर्थः भवति वाच्यात् अतादृशी व्यङ्ग्ये सति इदं काव्यं बुधैः गुणीभूतव्यङ्ग्यं मध्यमं च कथितम्। यथा पूर्वं प्रथमस्य काव्यभेदस्य द्वे संज्ञे कृते ध्वनिः उत्तमं च तथैव अत्र गुणीभूतव्यङ्ग्यं मध्यमं च इति द्वे संज्ञे क्रियेते। वाच्यात् यदि आन्तरालिकं व्यङ्ग्यं मध्यवर्ती व्यङ्ग्यं अतादृशं भवति, अर्थात वाच्यात् अनतिशयी भवति। वाच्यात् अधिकं चमत्कारी न भवति, तदा तु गुणीभूतव्यङ्ग्यनामकं मध्यम काव्यं स्वीकृतं भवति। अत्र तु पदेन उत्तमकाव्यत्वस्य मध्यमकाव्ये वस्तुतः व्यवच्छेदः न क्रियते। यतोहि यत्र मध्यमत्वं भवति तत्र केनचिदपि प्रकारेण ध्वनित्वम् अपि संभवति। अतः विवरणटीकायां प्रतिपादितं यदत्र तुकारेण ध्वनिगुणीभूतव्यङ्ग्ययोः परस्पर विविक्त विषयता न सूचिता, अपितु सांकर्यम् अपेक्षितं वर्तते। केवलं तु इत्यनेन केवलस्य ध्वनित्वस्य व्यवच्छेदः क्रियते। यत्र मध्यमं काव्यं भवति तत्र ध्वनिः अपि भवति। अतः ध्वनि गुणीभूतव्यङ्ग्ययोः सांकर्यं तत्र भवति। अतः ध्वनिगुणीभूतव्यङ्ग्ययोः सांकर्यस्य निषेधः यत्र तु शब्देन न विधीयते, अपितु केवलस्य ध्वनित्वस्य निषेधः क्रियते कि तत्र ध्वनिः एव काव्यम् उत्तमम् एव काव्यम् इति व्यवहर्तुं न शक्यते। अतएव उक्तं यत् तुकारेण अत्र
ध्वनिगुणीभूतव्यङ्ग्ययोः साङ्कर्यं न व्यवच्छिद्यते, किन्तु ध्वनिलक्षणस्य मध्यमकाव्यलक्षणत्वम्। अस्य अर्थः वर्तते ध्वनिकाव्यमेव क्वचित् मध्यमकाव्यत्वेन व्यवह्रियते, यत्र आन्तरालिकं व्यङ्ग्यं वाच्यात् अचमत्कारी भवति, तत्र मध्यमत्वस्य व्यवहारः कर्तुं शक्यते, अथवा ध्वनिगुणीभूतव्यङ्ग्ययोः साङ्कर्यस्य व्यवहारः यत्र कर्तुं शक्यते। यतो हि आनन्दवर्धनेन उक्तम् अस्ति यत् गुणीभूतव्यङ्ग्योऽपि ध्वनिरूपताम् अन्ते धत्ते। यदि रसादितात्पर्यं तत्र आलोच्यते तर्हि सर्वस्य काव्यस्य रसादौ एव पर्यवसानं भवति। अतः तत्र मध्यमकाव्येऽपि ध्वनित्वं सम्भवत्येव। उक्तम् आनन्दवर्धनेन प्रकारोऽयं गुणीभूत व्यङ्ग्योऽपि ध्वनिरूपतां धत्ते रसादितात्पर्य पर्यालोचनया पुनः। अत्र एवं निष्कर्षः जातः यत् वाच्यानतिशायि व्यङ्ग्यकं काव्यं मध्यमं गुणीभूतव्यङ्ग्यं च इति द्वाभ्यां नामभ्यां व्यवहर्तुं शक्यं वर्तते। आन्तरालिकस्य व्यङ्ग्यस्य वाच्यात् अचमत्कारित्वे सति मध्यमत्वस्य एवं गुणीभूतव्यङ्ग्यत्वस्य च तत्र व्यवहारः भवति। एवं तु शब्दस्य तात्पर्यं निरूपितं यत् एतादृशे स्थले ध्वनिरीत्येव व्यवहारः कर्तुं न शक्यते, अपितु मध्यम इति व्यवहारः, मध्यमं काव्यम् इति व्यवहारः कर्तव्यः। तत्र रसादिपर्यालोचनया ध्वनित्वस्यापि संभावना भवति। अतः ध्वनिगुणीभूतव्यङ्ग्ययोः साङ्कर्यं तु पर्यन्ते भविष्यत्येव इति तु शब्दस्य तात्पर्यं विचारितं वर्तते। वाच्यानतिशायि व्यङ्ग्यकं काव्यं वाच्यानतिचमत्कारि व्यङ्ग्यकं काव्यम्। आन्तरालिक व्यङ्ग्यकं काव्यं तत्र गुणीभूतव्यङ्ग्यम् उच्यते। वाच्यात् आन्तरालिकं व्यङ्ग्यं चमत्कारी न भवेत्। चमत्कारजनने वाच्यस्य आन्तरालिकस्य व्यङ्ग्यस्य च तुल्यतापि ग्रहीतुं शक्यते। यत्र वाच्यस्य आन्तरालिकस्य व्यङ्ग्यस्य च चमत्कारित्वं समानं, तत्रापि गुणीभूतव्यङ्ग्यत्वं भवति इति तुल्यप्राधान्यस्य गुणीभूतव्यङ्ग्यप्रकारविशेषस्य अपि अत्र ग्रहणं भवति। यथा पंचमे परिच्छेदे वाच्यव्यङ्ग्ययोः तुल्यप्राधान्येऽपि तुल्यचमत्कारित्वेऽपि गुणीभूतव्यङ्ग्यत्वम् एव स्वीकृतम् अस्ति। तर्हि एवं वक्तुं शक्यते यत् यस्मिन् काव्ये आन्तरालिकं व्यङ्ग्यं
वाच्यात् अधिक चमत्कारी न भवति तत्काव्यं मध्यमं गुणीभूत व्यंग्यं च बुधैः वैयाकरणमतानुसारिभिः आनंदवर्धनैः तदनुयायिभिश्च काव्यं कथितम्। मध्यमं काव्यं गुणीभूत व्यंग्यं काव्यं कथितम्। गुणीभूत व्यंग्यम् इत्यत्र गुणपदात् च्वी प्रत्ययः वर्तते अभूत तद्भावे। अत्र अगुणीभूतम् अपि व्यंग्यं गुणीभूतत्वेन कल्पितं भवति। वस्तुतः काव्यजन्ये आह्लादे अखंडास्वादे कस्य प्राधान्यं कस्य च अप्राधान्यं गुणीभावः इति न प्रतीयते। पश्चात् तु यदा विचारकाः काव्यं विचारयन्ति तदा तत्र व्यवस्थां कल्पयन्ति यदत्र वाच्यः गौणः वर्तते गुणीभूतः अस्ति अथवा व्यंग्यार्थः गुणीभूतः वर्तते। च्वी प्रत्ययेन ज्ञापितं यत् अत्र आन्तरालिके व्यंग्ये गुणीभावः आरोपितः वर्तते, अर्थात् पश्चात्तनैः विचारकैः तत्र व्यवस्था कृता वर्तते यदत्र आन्तरालिकस्य व्यंग्यस्य गुणीभावः अस्ति। एतदेव अतादृशी वाच्यादनतिशायिनी इति वृत्तिग्रन्थः लिखितः। अतादृशी इत्यनेन वाच्यात् अनतिशायिनी व्यंग्ये इत्यर्थः भवति। अस्य उदाहरणं दीयते यत् ग्रामतरुणं तरुण्या नवमञ्जुलमञ्जरी सनाथकरं पश्यन्त्या भवति मुहुर्नितरां मलिना मुखच्छाया। अत्र काचन तरुणी वर्तते, सा यस्मिन् ग्रामे वसति तस्मिन् ग्रामे एकः एव तरुणः वर्तते। तं ग्रामवासिन्यः अनेकाः असत्यः तरुण्यः कामयन्ते। कयाचित् तरुण्या स तरुणः बहुप्रयत्नेन सौभाग्यवशात् लभ्यते। अतः कस्याश्चित् तरुण्याः समयः आसीत्, स ग्रामतरुणः तां तरुणीम् उक्तवान्, यदद्य त्वं मया सह मेलनाय तत्र आगच्छ। त्वं यत्र नवानां बञ्जुलानाम् अशोकानां बीतसानां वा मञ्जर्यः सन्ति, नवबञ्जुलाः यत्र विराजन्ते, यत्र आच्छादितं स्थानं भवति कश्चित् तत्र द्रष्टुं न शक्नोति। अतः मया सह रन्तुं त्वया तत्र आगन्तव्यम्। किन्तु गृहकार्यादिवशात् सा तरुणी तत्र न गतवती, यत्र नायकेन संकेतः कृतः
यदत्र मंजुललता स्थाने त्वया आगन्तव्यम् इति। ततः स तरुणस्तु तत्र गतः, किन्तु तरुणः तत्रत्यानां मंजुलानां मञ्जरीः स्वकरे गृहीत्वा तरुण्याः उपगृहं वीथ्या गच्छति। तरुणी तं पश्यति, तदानीं तस्याः मुखकान्तिः मलिना जायते। एतदेव अत्र वर्णितम् अस्ति। भवति किं भवति? तर्हि उच्यते मुखच्छाया। मुखस्य छाया कान्तिः। छाया शब्दः कान्तिवाचकः। अत्र छाया सूर्यप्रिया कान्तिः इत्यमरकोशः वर्तते। छाया शब्दस्य अर्थः भवति सूर्यप्रिया, सूर्यस्य पत्नी, कान्तिः, प्रतिबिम्बम्, अनातपस्थानम्, अनातपश्च। छाया सूर्यप्रिया कान्तिः, प्रतिबिम्बमनातपः। अतः मुखस्य छाया मलिना भवति। किं भवति? तो मलिना भवति, कृष्णा भवति। कथं भवति? तन्नितरां भवति, अत्यधिकं भवति। किंच मुहुः भवति, पुनः पुनः मुखच्छाया मलिना भवति। कस्याः? तर्हि उच्यते तरुण्याः। या तरुणी वर्तते, तारुण्येन तत्र संभोगार्हता, कामातुरता च व्यज्यते। अतः तरुण्या, कीदृश्या तरुण्या? पश्यन्त्या, अवलोकयन्त्या। कम अवलोकयन्त्या? तर्हि ग्रामतरुणम्। अत्र ग्रामपदं तरुणस्य विशेषणत्वेन प्रयुक्तं। ग्रामस्य तरुणम्। एतेन द्योत्यते यत् ग्रामे तस्मिन् एक एव तरुणः वर्तते। अतः ग्रामस्थाः सर्वाः तरुण्यः तस्मिन् अनुरागं कुर्वन्ति। अतः ग्रामस्य अयं तरुणः। ग्रामसम्बन्धेन तरुणे सर्वतरुणी दुर्लभत्वं प्रतिदिनं द्योत्यते। एवं ग्रामस्य यः तरुणः, यः दुर्लभः, स कथञ्चित् अद्य सुलभः आसीत्। यदि मया तत्र संकेतस्थाने गन्तव्यम्, अतः अहं तत्र न गतवती, यतः विषादातिशयः तत्र प्रतिपाद्यते। ग्रामतरुणं पश्यन्त्याः कीदृशं? तो नवबञ्जुलमञ्जरी सनाथकरम्। नवानां बञ्जुलानां मञ्जरीभिः सनाथः युक्तः वर्तते। करः यस्य तं ग्रामतरुणं पश्यन्त्याः तरुण्याः मुखच्छाया, मुखकान्तिः अत्यधिकं पुनः पुनश्च मलिना भवति। एवं मुखच्छायायाः अतिशयेन पुनः पुनः मालिन्यम् अत्र वाच्यार्थः वर्तते। अत्र प्रकरणवशेन प्रकरणादि साहाय्येन व्यङ्ग्यं भवति यत् स तरुणः तरुणीं ज्ञापयितुम् इच्छति यत् त्वं संकेतं दत्तवती, त्वं तत्र न प्राप्ता, अहं तु तत्र गतः।
तत्र प्रमाणरूपेण बञ्जुलमञ्जर्यः मया स्वहस्तेन आनीताः सन्ति। एतादृश्यः बञ्जुलमञ्जर्यः अन्यत्र कुत्रापि न भवन्ति, तत्रैव भवन्ति यत्र मया संकेतः कृतः यत् त्वया आगन्तव्यम्। अहं तत्र गतः इति तरुणीं प्रत्यायनाय स्वकरेण स ग्रामतरुणः बञ्जुलमञ्जरीं वहति। अतः सामाजिकैः एतद्व्यङ्ग्यं ज्ञायते यत् बञ्जुललतागृहे दत्तसङ्केता नागता इति व्यङ्ग्यम्। बञ्जुललताकुञ्जे दत्तः सङ्केतः जयात् सा दत्तसङ्केता त्वं बञ्जुललतागृहे न गता आगता इति वस्तुरूपं व्यङ्ग्यम् अत्र प्रतीयते। एतद् व्यङ्ग्यं गुणीभूतं वर्तते, वाच्यात् अनतिशायी वर्तते, वाच्यात् चमत्कारी वर्तते। वाच्यं वर्तते मुखच्छायायाः मालिन्यं। मुखच्छाया मालिन्य रूपं यद् वाच्यं तदपेक्षया अत्र व्यङ्ग्ये अतिशयः नास्ति, चमत्कारः नास्ति, चमत्कारजनकत्वं नास्ति। अतः व्यङ्ग्यं गुणीभूतं तदपेक्षया, तस्य अपेक्षया, व्यङ्ग्यस्य अपेक्षया वाच्यस्यैव चमत्कारित्वात्, चमत्कारजनकत्वात्, आनन्दविशेषजनकत्वात् अत्र व्यङ्ग्यमेव आनन्दविशेषं जनयति। अत्र ग्रामतरुणम् इति पदेन द्योत्यते यत् अयं तरुणः बहूनां तरुणीनां वल्लभः वर्तते, ग्रामस्थानां बहूनां तरुणीनां वल्लभः अस्ति। अतः बहुवल्लभतया एतद् द्योत्यते यत् अयं मम कृते दुर्लभः। नायिका चिन्तयति अयं पुनः दुर्लभः जातः। एवं दुर्लभत्वम् अपि वस्तु व्यज्यते। बञ्जुलाः ये सन्ति ते नवाः सन्ति, मञ्जर्यः सन्ति, शाखाः विदताः सन्ति। तेषाम् अतः संकेतयोग्यता तत्र द्योत्यते। मुहुर्मुहुः सा नायिका तादृशं तरुणं दुर्लभं तरुणं पुनः दुर्लभं तरुणं मुहुर्मुहुः पश्यति। मुहुर्मुहुः दर्शनेन अत्र औत्सुक्यम् अपि प्रतीयते। पश्यति सा, तं तरुणं सा पश्यति। अनेन प्रतीयते तरुणं प्रति औत्सुक्यं वर्तते तस्याः। एवं औत्सुक्यरूपः अत्र व्यभिचारी भावः ध्वन्यते। पुनश्च मुहुः इति पदं दत्तम् इत्यनेन प्रतीयते यत् दर्शनस्य मध्ये विच्छेदः भवति। यदि विच्छेदः न स्यात् तदा मुहुपदस्य प्रयोगः न संगच्छते। यः कश्चित् किमपि कार्यं करोति, मध्ये विरमति, पुनः करोति, तदैव उच्यते अयं मुहुः करोति, पुनः करोति। तो मुहुः इति पदेन नायिका कर्तृक ग्राम तरुणकर्मकस्य दर्शनस्य मध्ये विच्छेदः प्रतीयते। अनेन विच्छेदेन तस्यां लज्जापि प्रतीयते कि
तम दृष्ट्वा नायिका मध्ये लज्जते अतः तद्दर्शनं सा निवारयति मध्ये विच्छिन्नति दर्शनम्। अतः मुहुरित्यनेन लज्जा दर्शनेन पुनः औत्सुक्यं च प्रतीयते। मुखच्छायायाः मालिन्येन विषादनामकः व्यभिचारी भावः द्योत्यते। यदा विषादः भवति विषादरूपा चित्तवृत्तिः जन्यते तदा निर्मलम् अपि मुखं भासमानम् अपि मुखं मलिनं भवति, मुखे कार्ष्ण्यम् आगच्छति। तो विषादस्य कार्यं वर्तते मुखच्छायायाः मालिन्यम् एवं च लज्जायाः कारणं वर्तते दर्शनस्य मुहुपदेन व्यक्तः विच्छेदः एवं च दर्शनम् औत्सुक्यस्य कार्यं वर्तते तेन औत्सुक्यस्य अभिव्यक्तिः। एवं अत्र लज्जा औत्सुक्यं विषादः इति व्यभिचारी भावाः अत्र ध्वन्यन्ते। पुनश्च नितरां भवति। नितराम् इत्यनेन तत्र विषादस्य अतिशयः द्योत्यते, किंच मुखच्छायायाः नितरां मालिन्यस्य हेतुः तत्र किं वर्तते इति यदि विचार्यते तर्हि प्रतिपाद्यते यत् गुरुजनः तां नायिकां तत्र गन्तुं न दत्तवान्। अतः गुरुजनं प्रति असूया अपि द्योत्यते। इत्थम् एभिः व्यभिचारी भावैः एवं च नायक रूपेण विभावेन मुखमालिन्यादि रूपेण अनुभावेन च तरुण्याः तं नायकं प्रति रतिः द्योत्यते। अतः एषा रतिः या वर्तते सा रतिः अनुचिता अस्ति। आलम्बनं हि अनुचितः वर्तते। अतः पर्यन्ते विप्रलम्ब शृङ्गाराभासः अत्र द्योत्यते। इत्थम् अत्र व्यङ्ग्यं मंजरी दर्शनेन व्यङ्ग्यं यत् अस्ति कि बञ्जुललताकृते गृहे दत्तसङ्केता त्वं नागता इति व्यङ्ग्यं वाच्यात् चमत्कारी नास्ति। तदपेक्षया वाच्यम एव चमत्कारी वर्तते। यतो हि तेन वाच्येन साक्षात् रसः व्यज्यते। वाच्यम हि विप्रलम्भ रसाभासस्य अनुभावः वर्तते। विभावानुभाव व्यभिचारिणः साक्षात् रसं व्यञ्जन्ति किंच रसी भवन्ति। अतः वाच्यस्यैव अत्र साक्षात् रसव्यञ्जकत्वं। मध्यवर्तिनः व्यङ्ग्यस्य तु वाच्यद्वारा एव रसव्यञ्जकत्वम् अत्र संभवति। केवलेन संकेतभङ्गरूपेण व्यङ्ग्यार्थेन तादृशः रसः मुखमालिन्यादि जननम् अकृत्वा व्यङ्क्तुं न शक्यते। एवं अत्र मध्यमकाव्यत्वस्य व्यवहारः कर्तुं शक्यते। इदं मध्यमं काव्यं पर्यन्ते तु रसपर्यालोचनया
ध्वनित्वस्यापि संभावनया गुणीभूतव्यङ्ग्यस्यापि काव्यस्य ध्वनौ एव पर्यवसानम् इति तु उक्तम्, किन्तु इदं मध्यमं काव्यम् इत्यपि व्यवहारः अनादिः वर्तते इति रूय्यकेण व्यक्तिविवेकव्याख्याने प्रतिपादितम् अस्ति। इत्थं वाच्यानतिशायि व्यङ्ग्यकं काव्यं गुणीभूतव्यङ्ग्यं मध्यमं च बुधैः कथितम् इत्यर्थः भवति। एवं मध्यमं काव्यं विचारितम्। अग्रे वर्तते शब्दचित्रं, वाच्यचित्रम्, अव्यङ्ग्यं, त्ववरं स्मृतम्। अत्रापि बुधैः इति पदम् एवं च इदम् इति पदं यत् वर्तते तदपि अनुवर्तनीयम्। अतः अव्यङ्ग्यम् इदं काव्यं बुधैः अवरं स्मृतम् इत्यन्वयः भवति। कीदृशं काव्यं तर्हि अव्यङ्ग्यम्। तत्र ध्वनिकाव्ये आन्तरालिकं व्यङ्ग्यं चमत्कारी वाच्यात् भवति। मध्यमकाव्येपि आन्तरालिकं व्यङ्ग्यं चमत्कारी तु भवत्येव, भवतु नाम वाच्यात् अधिकं चमत्कारं न जनयति। किन्तु तत्र मध्यमकाव्येपि व्यङ्ग्यस्य चमत्कारित्वं भवति। किन्तु तृतीयं यत् काव्यं वर्तते तत्र व्यङ्ग्यं चमत्कारी न भवति। तो न व्यङ्ग्यं यस्मिन् अत्र नय ईषदर्थे वर्तते, अतः ईषद्व्यङ्ग्यम् अर्थात् अस्फुटं व्यङ्ग्यम्, अस्फुटव्यङ्ग्यकं काव्यम् अवरं काव्यम् उच्यते इत्यर्थः जातः। पूर्वस्मिन् काव्यभेदद्वये आन्तरालिके व्यङ्ग्ये चमत्कारित्वं भवति। अत्र तु चमत्कारित्वं व्यङ्ग्ये न भवति, वाच्ये एव भवति। अतः अव्यङ्ग्यम् एतत् काव्यम् उक्तम्। अत्र अस्य भेदद्वयं वर्तते, शब्दचित्रम्, अर्थचित्रम्। अत्र अवरम् इत्यनन्तरं चित्रमित्यपि योजनीयम्। यथा पूर्वम् एकस्य काव्यभेदस्य संज्ञाद्वयं कृतं, ध्वनिः उत्तमं, गुणीभूतव्यङ्ग्यं मध्यमं, तथैव अत्रापि संज्ञाद्वयं कर्तव्यम् अस्ति। अवरं चित्रं च, तो अव्यङ्ग्यं काव्यं चित्रमिति पदेन अवरमिति पदेन च व्यवह्रियते अव्यङ्ग्यकाव्यस्य। एवं अत्रापि संज्ञाद्वयं भवति। अस्य भेदद्वयं भवति, शब्दचित्रं, वाच्यचित्रम् इति। चित्रशब्दस्य अर्थः आलेख्यं भवति। यथा भित्तौ अश्वस्य चित्रं भवति, चित्रतुर्गन्यायः भवति। तो चित्रशब्दस्य यदि अर्थः क्रियते रेखा समूहरूपः, ततः सिद्ध्यति यत् एतत् काव्यं नास्ति, काव्यस्य चित्रं वर्तते। यथा रामस्य चित्रं रामः न भवति, तथैव एतत् काव्यं नास्ति।
इति अत्र प्रतीयते। तत्र ध्वनिकारेण उक्तं वर्तते, एतत् चित्रं भवति, कुत्र यत्र व्यङ्ग्ये कवेः तात्पर्यं न भवति, व्यङ्ग्ये विवक्षा न भवति तत्र। अतः काव्यस्य अनुकारः अयं वर्तते, वस्तुतः काव्यं नास्ति इति ध्वनिकारस्य वचनेन प्रतीयते। ध्वनिकारेण उक्तं यत् प्रधानगुणभावाभ्यां व्यङ्ग्यस्येवं व्यवस्थिते उभे काव्ये तदन्यत् यत् तत् चित्रम् इति कथ्यते। एवं उभे काव्ये भवतः ततः अन्यत् यत् भवति केवल शब्दालंकार योजना, रसादि विवक्षा रहिता अर्थालंकार योजना वा तत्र चित्रमिति व्यवहारः भवति आलेख्यवत्वात्। अतएव उक्तं रसभावादि विषय विवक्षा विरहे सति अलंकार निबंधो यः स चित्र विषयो मतः। एवं ध्वनिकारस्य मते काव्यं यद्भवति, चित्रं काव्यं नास्ति इति केषाञ्चन मतम् अस्ति। किन्तु मम्मटः एतदपि काव्यत्वेन स्वीकरोति, किन्तु अवरत्वेन अधमत्वेन स्वीकरोति। तत्र अवरत्वस्य हेतुः वर्तते, काव्यं हि रसप्रधानं भवति, रसेनैव सुकुमारमतीनां कृत्याकृत्योपदेशः संभवति। केवलालंकार चमत्कार निबंधने सुकुमारमतीनां प्रवृत्तिः सानन्दं न भवितुम् अर्हति। तस्मात् कारणात् अत्र काव्यस्य अवरत्वं वर्तते। यतो हि रसः एव प्रधानरूपेण काव्ये विवक्षणीयः भवति, तद्द्वारा एव सुकुमारमतीनां प्रवृत्तिः अभीष्टा अस्ति। अस्तु, चित्रपदस्य अर्थः आश्चर्यम् अपि भवति, विस्मयः अपि भवति। एतादृशं काव्यं स्वच्छन्दोल्लच्छलदच्छकच्छ इत्यादि काव्यं पठित्वा सहृदयः विस्मयम् अनुभवति कि एतादृशी कवेः प्रतिभा वर्तते। एतया प्रतिभया एतादृशं काव्यं तेन कृतम्। अति प्रयासः कविना कृतः। अतः तस्य कवेः प्रतिभां प्रति विस्मयः जायते। अतः विस्मयकारित्वात् अपि चित्रम् उच्यते। किन्तु चित्रपदेन अत्र मम्मटः वदति, आश्चर्यकारित्वं नाम भवतु, किन्तु काव्यत्वं तत्र स्वीकरणीयं। चित्रमिति गुणालंकारयुक्तम् एतादृशं काव्यं भवति यत्र गुणाः तिष्ठन्ति। गुणाः अर्थात् गुणशब्देन यत्र गुणाभिव्यञ्जकाः विवक्षिताः। तो गुणाभिव्यञ्जकाः शब्दाः अर्थाश्च यत्र भवन्ति, एवं अलङ्काराश्च यत्र भवन्ति, तादृशम् अस्फुटव्यङ्ग्यं काव्यं चित्रमिति कथ्यते। अव्यङ्ग्यमिति स्फुटप्रतीयमानार्थरहितं। कारिकायां यत् अव्यङ्ग्यम् इति पदं प्रयुक्तं, तत्र नय यः प्रयुक्तः वर्तते, तस्य अर्थः स्फुटीकृतः कि स्फुटप्रतीयमानार्थरहितम्। एवं गुणाभिव्यञ्जक
वर्णयुक्त युतम अलंकार युतम अस्फुट व्यंग्यम काव्यम बुधैः चित्रम अधमं च कथितम इति तात्पर्यं भवति। कारिकायां प्रयुक्तस्य अवर शब्दस्य विवरणं विधीयते अवरम अधमम इति। तत्र शब्दचित्रस्य उदाहरणं दीयते। स्वच्छन्दोच्छलदच्छकच्छकुहरच्छातेतराम्बुच्छटा मूर्छन्मोहमहर्षिहर्षविहितस्नानाह्निकाह्नायवः भिद्यादुद्यदुदारदर्दुर्दरी दीर्घादरिद्रद्रुम द्रोहोद्रेकमहोर्मिमेदुर्मदा मंदाकिनी मंदताम् इति। अत्र मंदाकिन्याः वर्णनं वर्तते। कस्याः? मंदाकिनी तु गंगा उच्यते। मंदाकिनी वियद्गंगा या गोमुखात् निःसरन्ती वंगसागरे निपतति सा मंदाकिनी यत्र वर्णिता। अपरे वर्णयन्ति कथयन्ति यत् चित्रकूटे दर्दुर्पर्वतसमीपे या वहति मंदाकिनी, या मंदाकिनी सत्या अनुसूयया अवतारिता तस्याः वर्णनं वर्तते इति व्याख्याकारेषु भवति वैमत्यं। किन्तु गंगापरत्वेनैव व्याख्यानम् अधिकं वर्तते। अतः एकमाश्रित्य अस्य पद्यस्य भावार्थः उच्यते। अत्र भिद्यात् इति क्रियापदं वर्तते। भिद धातोः आशीर्लिङ्गि रूपम् अस्ति भिद्यात्। भेदनं कुर्यात्, नाशयेत्। का तर्हि उच्यते मंदाकिनी। मंदाकिनी गंगा या वर्तते सा भिद्यात्। किं भिद्यात्? तम मंदताम् अज्ञानम्। मंदः यः वर्तते तस्य मंदस्य अर्थः अज्ञः। तमंदतां भिद्यात् विनाशयेत् मंदाकिनी। केषां तर्हि उच्यते वह युष्माकम्। युष्माकं मंदतां मंदाकिनी भिद्यात्। सा कीदृशी वर्तते तस्य विवरणम् अस्ति। पुनः कदा भिन्द्यात् तर्हि भिद्यात् तर्हि आहनाय शीघ्रं। कीदृशी? स्वच्छन्दोच्छलदच्छकच्छकुहरच्छातेतराम्बुच्छटा मूर्छन्मोहमहर्षिहर्षविहितस्नानाह्निकाः। स्वच्छन्दं निर्बाधम् उच्छलन्ति एवं च अच्छानि कच्छकुहरेषु कच्छस्थ छिद्रेषु अथवा कच्छेषु कुहरन्ति शब्दायमानानि यानि सन्ति छातेतराणि। छातं नाम दुर्बलं, ततः इतराणि अर्थात् प्रबलानि यानि सन्ति अम्बूनि। तेषाम् अम्बूनां जलानां छटाभिः प्रवाहैः मूर्छन् वर्तते, नश्यन् वर्तते मोहः अज्ञानं येषाम् एतादृशाः ये महर्षयः सन्ति तैः महर्षिभिः हर्षेण आनंदेन विहितं वर्तते स्नानम् एवं च आहनिकं दैनिकं कृत्यं यत्र विहितं वर्तते सा मंदाकिनी मंदतां भिद्यात्। अथवा अम्बुच्छटा इति विग्रहः। अम्बूनां छटा प्रवाहः या प्रवाहाः। सा अम्बुच्छटा कीदृशी वर्तते? अम्बुप्रवाहाः कीदृशाः सन्ति? तत्स्वच्छन्दरूपेण उच्छलन्तः सन्ति। अच्छेषु कच्छकुहरेषु तटस्थछिद्रेषु छातेतराश्च सन्ति प्रबलाश्च सन्ति। ये याः छटाः प्रवाहाः
ताभिः महर्षीणां मोहः तत्र नश्यति, ते आनन्दिताः सन्ति, तैः स्नानं दैनिकं कृत्यं यत्र विधीयते। एवं पुनः कीदृशी तो उद्यदुदार दरदुर्दरी दीर्घा दरिद्रद्रुमद्रोहो द्रेक महोर्मि मेदुर्मदा इति एकं अपरं विशेषणं वर्तते। तत्र उद्यन्तः, उदयन्तः, उच्छलन्तः, उदाराः, दर्दुराः सन्ति, मण्डूकाः सन्ति, यासु एतादृश्यः याः सन्ति दर्यः कंदराः, तासां कंदराणां अथवा तासु कंदरासु याः सन्ति दीर्घाः शाखापत्र युक्ताः अदरिद्राः परिपूर्णाः द्रुमाः महान्तः, तेषां यः द्रोहः वर्तते, पातनं वर्तते, तेन यः उद्रेकः जातः वृद्धिः, तेन उद्रेकेन महान्तः महत्यः ऊर्मयः तरंगाः ये जाताः, तैः तरंगैः ऊर्मिभिः मेदुरः घनः मदः गर्वः अहंकारः यस्याः प्रतीयते, सा मंदाकिन्याः तटेषु छिद्रेषु उच्छलन्तः, तत्र महान्तः दर्दुराः सन्ति मण्डूकाः, तासु दरीषु एव दीर्घाः शाखापत्रपरिपूर्णाः द्रुमाः सन्ति, तेषां द्रुमाणां पातनं करोति गंगा, तेन पातनेन तस्याः ऊर्मयः वर्धिताः भवन्ति। अतः वृद्धाभिः ऊर्मिभिः वृद्धैः तरंगैः तस्याः एवं घनः मदः तत्र प्रतीयते। अन्यत्र दर्दुरपदेन दर्दुरनामकः पर्वतः वर्णितः, तत्तु अन्यत् वर्तते। अत्र एतदेव वक्तव्यं भवति यदत्र कवेः तात्पर्यम् अनुप्रासालङ्कारे वर्तते, अतः अनुप्रासालङ्कारस्य अत्र प्राधान्यं वर्तते। अत्र मंदाकिनी विषयकः यद्यपि रतिभावः प्रतीयते, किन्तु सरतिभावः तात्पर्य विषयः अत्र नास्ति, अतः व्यङ्ग्यस्य रतिभावस्य अस्फुटता वर्तते। एवं च अत्र दीर्घः समासः, किंच छकारादयः रेफादयश्च वर्णाः ओजो गुणस्य व्यञ्जकाः सन्ति, अतः ओजो गुण व्यञ्जक वर्णयुक्तम् अनुप्रासालङ्कारयुक्तं च एतत् काव्यं चित्रम् उच्यते, अवरं च उच्यते मम्मटमतेन। व्यङ्ग्ये तात्पर्य विषयाभावात् अस्फुटत्वम्, अतः अत्र शब्दचित्रं वर्तते शब्दालङ्कारयुक्तत्वात्। अर्थचित्रस्य उदाहरणं दीयते हयग्रीववधनामकात् काव्यात्। विनिर्गतं मानदमात्ममन्दिरात् भवत्युपसृत्य यदिच्छया पियं ससंभ्रमेन्द्रद्रुतपातितार्गला निमीलिताक्षीव भियामरावती। हयग्रीवनामकस्य दैत्यस्य वधः भगवता विष्णुना हयग्रीवरूपेण कृतः इति पौराणिकी कथा वर्तते। तामेव समाश्रित्य विरचितम् एतत् काव्यं हयग्रीववधनामकम् इति प्रसिद्धम् अस्ति। तत्र हयग्रीवस्य अत्र प्रभावः वर्णितः अस्ति कि यदा हयग्रीवः स्वेच्छयापि स्वगृहात् निःसरति स्म, तदा इन्द्रः भीतः भवति। शीघ्रमेव स अमरावत्याः स्वर्गस्य कपाटयोः पिधानं करोति, यतत्र स समागत्य पुनः उपद्रवं न कुर्यात् इति तात्पर्यं वर्तते।
अत्र अस्ति भवति। का भवति? अमरावती। स्वर्गः अमरावती नगरी भवति। किं भवति? तो निमीलिताक्षी इव। निमीलिते अक्षिणी यया या यस्याः सा निमीलिताक्षी इव। अमरावती भयेन स्वकीये अक्षिणी निमीलयति। कीदृशी सा? तो ससंभ्रमेन्द्र द्रुतपातितार्गला। संभ्रमेण भयेन सहितः यः वर्तते इन्द्रः तेन द्रुतं शीघ्रं पातितम् अर्गलम्। अर्गलमेव पातितं मन्ये। भयातिशयेन कपाटपिधानं न कृतं, केवलम् अर्गलम् एव न्यस्तम्, अथवा कपाटं पिधाय अर्गलं न्यस्तं। यस्यां सा ससंभ्रमेन्द्रद्रुतपातितार्गला अमरावती धिया निमीलिताक्षीव भवति। यदि काचन नायिका बिभेति तर्हि सा अक्षिणी नेत्रे निमीलयति इति प्रसिद्धं वर्तते। किं कृत्वा? तर्हि उच्यते उपसृत्य कर्णोपकरणिकया, न तु साक्षात् श्रुत्वा। कं श्रुत्वा? तर्हि उच्यते यं हयग्रीवं श्रुत्वा। कीदृशं हयग्रीवं? तो विनिर्गतम् आत्ममन्दिरात्, आत्मनः मन्दिरात् गृहात् यदृच्छयापि यदि सः निसरति हयग्रीवः, तर्हि हयग्रीवं दृष्ट्वा इन्द्रः भीतः भवति। एवं अमरावत्याः एतादृशी अवस्था तत्र जायते। पुनः कीदृशः हयग्रीवः वर्तते? मानदः वर्तते। यः मानं शत्रूणां मानं द्यति, खण्डयति, विनाशयति। एवं च मित्रेभ्यः यः मानं सम्मानं ददाति स मानदः। स्वेच्छयापि स्वगृहात् यदा हयग्रीवः निःसरति तदा तं दृष्ट्वा इन्द्रः शीघ्रम् अर्गलं पातयति, येन पिहितकपाटा या वर्तते अमरावती सा निमीलिताक्षी इव प्रतीयते। अत्र हयग्रीव दर्शनेन इन्द्रे भयं भवति। अतः तत्रत्याः ये जनाः सन्ति, देवाः ये सन्ति स्वर्गे, ते एव वस्तुतः स्वकीयम् अक्षि निमीलयन्ति। एवं अक्षि निमीलन कर्तृत्वं यत् अमरावती वासिषु वर्तते तत् अत्र अमरावत्याम् उत्प्रेक्षितम् अस्ति। एवं च हयग्रीव निष्क्रमणस्य श्रवणस्य कर्तृत्वं तत्र इन्द्रे वर्तते, अथवा अमरावती वासिषु देवेषु वर्तते। किन्तु तत् उपश्रवणकर्तृत्वम्, इन्द्रादिनिष्ठम् उपश्रवणकर्तृत्वम् अत्र अमरावत्याम् आरोपितम् उत्प्रेक्षितं वर्तते। अतः उपसृत्य इव निमीलिताक्षी इव भवति। एवं अत्र अक्षि निमीलन कर्तृत्वस्य हयग्रीव विषयकोपश्रवणकर्तृत्वस्य च अमरावत्यां संभावना वर्तते। वस्तुतः ही अमरावत्यां अक्षि निमीलन कर्तृत्वम् उपश्रवण कर्तृत्वं नास्ति। अतः तदभाववत्वेन प्रमिता या वर्तते अक्षि निमीलन कर्तृत्वा भाववत्वेन प्रमिता या वर्तते अमरावती, तत्र अक्षि निमीलन कर्तृत्वं कविना उत्प्रेक्षितम्। अतः उत्प्रेक्षालंकारे एव अत्र कवेः तात्पर्यम्। यद्यपि अत्र भयमपि वर्णितं, किन्तु भिया इत्यनेन भयपदेन भयानकः रसः तत्र वाच्यीकृतः। किंच भयानकः रसः अधम प्रकृतित्वेन वर्ण्यते। इन्द्रस्तु
उत्तम प्रकृतिकः वर्तते, अतः भयानकः तत्र रसत्वं प्राप्तुं नार्हति। एवं च हयग्रीवस्य प्रभावः, हयग्रीवस्य उत्साहः अत्र यद्यपि व्यज्यते तथापि वीररसः तत्र नास्ति, यतो हि स प्रतिनायकः वर्तते। प्रतिनायकगतः यः उत्साहः स वीररसत्वेन न स्वीक्रियते, यतो हि प्रतिनायकः अन्ते नायकेन पराजीयते। केवलं नायकस्य उत्कर्षं द्योतयितुं तत्र प्रतिनायकस्य उत्कर्षः प्रतिपाद्यते। अतः वीररसस्यापि स्फुटत्वम् इति वक्तुम् अत्र न शक्यते। नायकनिष्ठः उत्साहः वीररसत्वं प्राप्तुं नार्हति, यतो हि उक्तं अस्ति वंशवीर्य श्रुतादीनि वर्णयित्वा रिपोरपि तज्जयात् नायकोत्कर्ष वर्णनं च भिनोति नः। एवं वीरस्य व्यङ्ग्यता एवं अन्येषामपि व्यङ्ग्यता यत्र पदार्थानां सूचिता टीकासु वर्तते, किन्तु कवेः तात्पर्यं तत्र नास्ति। अतः तात्पर्यविषयत्वाभावेन सन्नपि व्यङ्ग्यार्थः अत्र स्फुटः नास्ति। उत्प्रेक्षालङ्कारः एव अत्र तात्पर्यविषयीभूतः वर्तते। अतः व्यङ्ग्यस्य अस्फुटता अत्र संभवति। अत्र ससंभ्रमेन्द्रद्रुतप्रातितार्गला इति समासः, वर्णाः एवं च अर्थश्चापि ओजोगुणस्य व्यञ्जकः यत्र वर्तते। अतः गुणयुक्तम् उत्प्रेक्षालङ्कारयुक्तं च इदं यत् काव्यं वर्तते अस्फुटव्यङ्ग्यं, स्फुटप्रतीयमानार्थरहितं व्यङ्ग्यं यत्र अस्ति, एतादृशं काव्यं चित्रम् अवरं च उच्यते इति मम्मटेन प्रतिपादितम्। एवं वाच्यात् चमत्कारी यत्र आन्तरालिकं व्यङ्ग्यं भवति तत् काव्यं ध्वनिः उत्तमं च उच्यते। वाच्यात् अनतिचमत्कारी व्यङ्ग्यं भवति आन्तरालिकं व्यङ्ग्यं यत्र तत् मध्यमं काव्यं गुणीभूत व्यङ्ग्यं काव्यं भवति। यत्र तु व्यङ्ग्यम् अस्फुटं भवति तो अस्फुट व्यङ्ग्यम् एवं च गुणालंकार युक्तं यत् भवति, गुणाभिव्यञ्जकैः अलङ्कारैश्च युक्तं यत् काव्यं तत् अवरं भवति इति त्रिविधं काव्यं मम्मटेन प्रतिपादितम्।